लगेच यो होईल बघ लाल मस्त केलं म्हणजे नारळ नारळ पण टाकू नारळ टेकलो मजा येते मी तर नाही खावाल पण ठेव म्हण एक नारळ गुळ हा आणि हे मिक्सर मध्ये वाटायच आईला नाडीवर वजन तिकडे घेऊन ना

निलये जय सर्वकलात्मिके जय ब्रह्मात्मिके परात्मिके जय नारायणिशान्ते जय श्रीलिते रमे जय विजये देवीश्वरि श्रीदे जयधिधे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मिमहतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम् दृशश्चन्द्रार्कदहनादिशः कर्णा भुजः सुराः मरुतस्तु तवोच्छास्वावाचस्ते श्रुतयो मताः क्रीडा ते लोकरचनासखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्याहेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाथे सरस्वती महीरुहास्तेङ्गरुहाः प्रभातं वसनं तवा आदौ दया धर्मपत्नी ससर्जनिखिलाः प्रजाः हृस्थात्वं व्यापिनी लक्ष्मीः मोहिनीत्वं तथा परः चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाम्कुशेक्षुकोदण्डपद्ममालालसत्करा वैष्णवीं परा श्रीदेवा उवाच